आदित्याय विद्महे दिवाकराय धीमहि तन्नो सूर्यो प्रचोदयात्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ अस्तो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतगमय। ॐ सर्वेषां स्वस्तिर्भवतु। ॐ सर्वेषां पूर्णं भवतु। ॐ सर्वेषां मङ्गलं भवतु। ॐ सर्वेषां शान्तिर्भवतु। ॐ शान्ति शान्ति शान्तिः।